परिपन्थिनां निजदृशा रुन्धानमिन्धानया दत्तं येन दया सुधाम्बुनिधिना पीत्वा विशुद्धं पयः कालेन करिशैलकृष्णजलदः काङ्क्षाधिकं वर्षति कालेन करिशैलकृष्णजलदः काङ्क्षाधिकं वर्षति। एक भक्तंबर का भी कहिए, हम कह देंगे तो साथ में बोलेंगे ना, बोलिए। बोलिए। भक्तामर प्रणते मौले मणि प्रभाण उद्योतिकं दलित पापितमो वितानं सम्यक् प्रणम्य जनिपादयुगं युगाद आलम्बनं भवजले पतितं जनानां। ये पहला श्लोक है, पहला ही इतना तो याद है। वही तो सुनना चाहते थे आपसे। अत्र उपस्थितान् सर्वान् प्रणम्य महावीरजयन्ती महोत्सवः अस्माभिः अस्माकं लालबहदूर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य दर्शनशास्त्रपीठान्तर्गत जैनविभागेन आयोजिते अस्मिन् कार्यक्रमे यदाहम् अस्माकं कुलपतिमहोदयानां सकाशे निवेदितवान् तदानीं ते तावत् एवं असूचयन् भवान् तत्र भवतु, अहं तस्मिन् समये अन्यत्र व्यापृतः भविष्यामि, अतः ते अत्र आगन्तुं न पारयन्ति। अतः यद्यद् मया अनुष्ठीयते तत्सर्वम् अस्माकं कुलपतीनां तावत् अनुज्ञया एव आदेशेनैव एतादृशकार्यक्रमाः अस्माभिः आयोज्यन्ते। तदर्थं ते तावत् वस्तुतः धन्यवादार्हाः। तदर्थं ते वारं वारं स्मर्तव्याः अस्माभिः, न केवलं प्रातस्मरणीयाः। प्रातस्मरणीयाः केचन भवन्ति, संकाय अध्यक्षः, विभागाध्यक्षः इत्यादयः, परन्तु अस्माकं कुलपतीनां तावत् भावः तादृशः अस्ति। अतः तेषाम् आज्ञया प्रवर्तमाने अस्मिन् कार्यक्रमे महावीरजयन्ती इत्युच्यते। वृषभदेवमारभ्य महावीरपर्यन्तं 24 तीर्थङ्कराः आसन्। तदनु तावत् तीर्थङ्कराणाम् आविर्भावः न जातः। तेषां यद्यपि ते तावत् वेदस्य प्रामाण्यत्वेन स्वीकारं नैव कुर्वन्ति, तदापि वेदोक्तविषयान्येव प्रबोधयन्ति। यदा तैत्तिरीयोपनिषदि वेदमनूच्चाचार्यो अन्ते वासिनमनुशास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः युक्ता आयुक्ताः मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव इत्यादि उपदेशाः ये अस्माकं वेदे तावत् अस्माकं कृते वेदमात्रा तावत् उपदेशाः, ते एव उपदेशाः तावत् प्रायशः सर्वैः आचार्यैः सम्प्रदायस्थैः। यद्यपि अनेकान्तजैनमहोदयेन उक्तम्, आरामभूतन् महोदयः भक्तामरस्तोत्रं तावत् रटित्वा तत्र पारितोषिकं लब्धवान्, तद् पारितोषिकार्थं तत्र गतवान्, तेन अहं किं जैनो जातो वा? तथा नास्ति, तथा वक्तुमेव न शक्यते। यावती भावना तावत् जैनानां सामाजिकानां भवति, तावती भावना अन्येषां तावत् आचार्याणां न भवति। तत्तु तावत् तेनैव भाव्यम्। अनेन किं भवति, अन्यस्य सम्प्रदायस्य अस्माभिः दूषणं कदापि न कर्तव्यं। बहुत सुंदर, यही है, यही होना चाहिए। तदेव अस्माकं लक्ष्यम्। अस्माकं पूर्वजैः आचार्यैः तावत् एवम् अस्माकं कृते उपदेशः कदापि न दत्तः। अस्माकं योऽयं सम्प्रदायः अस्ति, यस्मिन् सम्प्रदाये वयम् आगताः, तमेव सम्प्रदायम् आधारीकृत्य प्रचारप्रसारादिकं यदि वयं सम्यक् कुर्मः, तदानीमेव वयं साम्प्रदायिकाः इति वक्तुं प्रभवामः। एतादृशकार्यक्रमेषु यतोहि आधुनिककाले सर्वत्र गच्छन्ति तत्र पालिटिक्स् जनाः, यत्र ते गच्छन्ति तत्रैव ते तोपिं निर्मान्ति, तत्र गच्छन्ति अन्यत्र एवं गच्छन्ति। तथैव अस्माकं तावत् सम्प्रदायः तथा न। तद्वत् अस्माकं ये जैनाचार्याः आसन् तत्र महावीराः, तेषां तावत् बोधनं, तेषां तावत् अस्माकं कृते उपदेशाः
कियन्तः कथम् आसन् इति भवन्तः एकवारं सम्यक् अवलोकयन्ति चेत् अहिंसा अस्माकं शास्त्रे अहिंसा परमो धर्मः सत्यं सत्यं वद नानृतं वदेत् सत्यं वद नानृतं वदेत् इति उभयता उपदेशः दत्तः इत्युक्ते सत्यकथनम् आवश्यकम् अनृतकथनं नावश्यकमिति एवन्नु परन्तु एकेन वराकेन पृष्टं सत्यं वद इति कथनेन तावत् सत्यकथनं तावत् जातं किमर्थम् नानृतं वदेत् इत्युक्तम् इति चेत् तस्य समाधानम् उच्यते हे मूर्ख सत्यं वद इति कथने भवान् सत्यं कदाचित् कथयति परन्तु अनृतं न कथनीयमिति नोक्तं किल अतः अनृतमपि कदाचित् वक्तुं शक्यते इति किल भवान् चिन्तयति तदर्थं नानृतं वदेत् इत्युक्तं कथं सत्यान्न प्रमदितव्यं कथं तावत् सत्यस्य संरक्षणं तावत् तत्र भगवती श्रुति तावत् करोति इति भवन्तः सर्वे तावत् एकवारम् अवलोकयन्तु तादृशः सम्प्रदायः अस्माकं सम्प्रदायः सम्प्रदायेषु अन्यतमः सम्प्रदायः अयं जैनसम्प्रदायः तत्र ये आचार्याः सन्ति अहिंसा सत्यम् अपरिग्रहः अस्तेयं ब्रह्मचर्यम् इत्यादि ये उपदेशाः सन्ति ते सर्वेपि उपदेशाः तावत् मूलतः अस्माकं सम्प्रदाये सन्ति इत्यत्र न केनापि तत्र विप्रतिपत्तिं कर्तुं नैव शक्यते अतः तादृशसम्प्रदाये वस्तुतः तेषां सम्प्रदाये अनेकान्तवादः इति कश्चन वादः अस्ति अनेकान्तवादस्य व्याख्यानं बहुभिः अनेकान्तैः बहुधा कृतं परन्तु वास्तविकः अनेकान्तवादः एकं सत् विप्राः बहुधा वदन्ति इति उक्तं किल एकस्य सत्यपदार्थस्य ज्ञानसम्पादनार्थम् अनेके मार्गाः सन्ति इत्येव मार्गबाहुल्यं तत्र उक्तं यतोहि एक एव मार्गः अस्ति चेत् कस्यापि प्रवृत्तिः न जायते संध्या समये कर्तव्या इति अहरः संध्याम् उपासीत इति अस्मान् बोधयति परन्तु कालविलम्बः जातः जाते कालविलम्बे नैव कर्तव्या इति प्रायश्चित्तं कृत्वा करोति इति उच्यते नो चेत् कालः जातः अतः श्वः पश्यामः इति परन्तु अनुष्ठेये कर्तव्ये तात्पर्यम् अस्माकं तावत् सम्प्रदाय उपदेष्टॄणाम् अतः तादृशरूपेणैव अत्रापि अनेकान्तवादेपि एकं सत् विप्राः बहुधा वदन्ति इत्यत्र एकस्मिन् धर्मिणि विरुद्ध नानाधर्माः सन्ति इति तावत् अस्माभिः नावगन्तव्यं ये सत्यं तु एकमेव भवितुमर्हति एकमेव भवेच्च अतः तादृशसत्यान्वेषणे तावत् बहवः प्रकाराः सन्ति परन्तु जैनाचार्यैः एतादृशमेव तत्त्वम् आधारीकृत्य महान्तः ग्रन्थाः अनेके ग्रन्थाः विरचिताः सर्वत्र तावत् सर्वेषां ग्रन्थानाम् अवलोकनेन तावत् अस्माकं कृते किं फलं भवति सम्यक् दृष्टिः सम्यक् ज्ञानं सम्यक् चरित्रम् एतत्त्रयमेव अस्माकं कृते आवश्यकमस्ति एवं आदौ तावत् सम्यक् दृष्टिः मीमांसकैः यदा क्रियते नान्येन वराकेन कर्तुं शक्यते यतोहि स्वतःप्रामाण्यवादिनः ते आचारप्रथमो धर्मः इति तावत् सर्वमहोदयाः असन्ति तथापि अहं वच्मि अतः यतोहि प्रामाण्यं स्वतः इति ये वदन्ति तावत् आदौ तावत् अयं समीचीनः इत्येव यस्कोपि नूतनः आगतः चेत् अत्र अस्माकं संकाये तावत् 6 वा 7 वा विद्वांसः नियुक्ताः सन्ति ते सर्वे तावत् यावत्पर्यन्तं साधवः तावत्पर्यन्तं साधवः यावत्पर्यन्तं तेषां तावत् वास्तविकस्वभावः न प्रकटीक्रियते परन्तु आदौ सर्वे साधवः एतत्तु सत्यं न केनापि अयं तावत् आगमनसमये एव अयम् असाधु इति वयं कथं वक्तुं पारयामः परन्तु अप्रामाण्यं तावत् परतः एव भवति किल एवं किल अतः कारणवशात् एवं भवति अधुना एव शिरः कम्पनं भवति किञ्चित् समाधानं जातम् अतः स्वतःप्रामाण्यवादिनाम् अस्माकं मते तावत् सम्यक् दृष्टिः इत्युक्ते दर्शनं नाम किं दृष्टिरित्युक्ते आत्मा वा अरे द्रष्टव्यो श्रोतव्यो मन्तव्यो नितिध्यासितव्यः इति किल अस्माकं तावत् वेदस्य उपदेशः श्रुतेः उपदेशः तत्र दर्शनसमानाकारता कथं भवति आदौ अस्माभिः तादृशदर्शनीयं यद्वस्तु अस्ति तदुपरि बहुभ्यः यदुच्यते तत्सर्वं श्रवणं कर्तव्यं श्रवणमनननिधिध्यासनेनैव आत्मसाक्षात्कारः भवति किल अस्माकं सम्प्रदायः अतः सम्यक् दृष्टिरावश्यकी सम्यक् दर्शनार्थम् अत्यन्तं ज्ञानम् आवश्यकं सम्यक् ज्ञानं
ज्ञानं यावत् पर्यन्तं क्रियया विना तिष्ठति तावत् पर्यन्तं ज्ञानस्य ज्ञानत्वमेव नास्ति। अहं सम्यक् तत्र वदन्ति अहिंसा अहिंसा इति वयं वदामः, का नाम अहिंसा? मनोवाक्कायैः मनसा कर्मणा वाचा भवति चेदपि सर्वेष्वपि अहिंसात्वम् अस्ति वा न वा? अस्त्येव। अहिंसा इत्युक्ते न केवलं तत्र शरीरपीडनमेव हिंसा, शरीर न पीडनम् अहिंसा इति न। यदि समये आगत्य यदि वयं न पाठयामः छात्राणां कृते अस्माभिः अहिंसा विधीयते। छात्राः अयम् आचार्यः अस्मान् बोधयति इति दिशैव आगच्छति किल, किं सा न हिंसा भवति वा? अतः अहिंसायाः तावत् महत्त्वं बहुधा विचारितं शास्त्रज्ञैः। स एव विचारः अस्माकं जैनाचार्यैरपि तत्र विचारः विचारितः स्यात्। अतः तादृश आचार्याणां स्मरणं तावत् यदि अस्माभिः नैव क्रियते चेदेव आश्चर्यं भवति। क्रियते चेत् अस्माकम् अनुष्ठेयम्, अस्माभिः अनुष्ठेयं यत् कर्तव्यम् अस्माभिः क्रियते। अनेन आचार्येण उक्तं, यदा मम डीन् पदम् आगतं वर्षत्रयात् पूर्वं तदानीं प्रथमः कार्यक्रमः महावीरजयन्ती मया अस्माभिः अनुष्ठितः। अधुना अन्तिमः कार्यक्रमः इति वक्तुं नैव शक्यते, तत्पूर्वम् अस्माभिः अनुष्ठितं। यतोहि जैनाचार्य यावत्पर्यन्तं वयं जीवेम तावत्पर्यन्तं एतादृश आचार्याणां तावत् असगत् स्मरणम् अस्माभिः क्रियते एव, कर्तव्यमेव। परन्तु इतः परम् अहम् आह्वयामि चेत् के आगच्छन्ति इति विषयः भिन्नः, तद् द्रष्टव्यं। परन्तु एते तु आह्वयन्ति एव। अतः तावत् अद्यतनकार्यक्रमस्य येषाम् आचार्याणाम् उपरि अयं कार्यक्रमः अस्माभिः अनुष्ठीयते तेषाम् आचार्याणां तावत् आशीर्वादेन तेषामपि अनुग्रहः अस्माकं कृते अत्यन्तम् आवश्यकः। यदा अहिंसादिकं तैः यद् बोधितं, सत्यकथनादिकं यदैः बोधितं, तदेव यदि वयं सम्यक् अनुष्ठानं कुर्मः चेत् तदानीमेव एतादृश आचार्याणां एतादृशकार्यक्रमस्य सफलता तदानीमेव भवति इति एकं कार्यक्रमस्य लक्ष्यमासीत्। द्वितीयः कार्यक्रमः यथा जैनाचार्याणां मते विशिष्य वैष्णवानामपि अस्ति क्षमायाचना इति। अहं सर्वेषां, यतोहि मम अद्य अन्तिमः तावत् तत्र दिनमस्ति, अतः क्षमां याचे। यतोहि संवत्सरत्रिषु ये तावत् तत्र अस्माकं कार्याणि अस्माभिः अनुष्ठितानि तानि सर्वाण्यपि तावत् वस्तुतः कार्यालयीनि वैयक्तिकं किमपि नासीत्। तत्र कार्यालयकरणसमये क्षमायाचना इत्युच्यते किल, एकस्मिन् दिने भवतां तावत् अस्ति किल, तद्वत् क्षमावाणी अद्यतनीया मदीया इत्युक्ते ये अत्र आचार्याः बहवः तत्र उपविष्टाः सन्ति, ये आचार्याः न सन्ति ते अपि भवन्तः तावत् तानपि श्रावयन्ति इति कृत्वा सर्वेषां कृते कश्चन कार्यक्रमः अस्माभिः एतावत्पर्यन्तं वर्षत्रयेषु योजितः। ते सर्वोऽपि कार्यक्रमाः भवतां साहाय्येन ये सर्वेषां तावत् ऐकमत्येन मया तावत् धन्यवादादिकं प्रकटीकर्तुं शक्यते। यः कश्चन कार्यक्रमः सः विरामे वा भवतु, विद्यालये भवतु, विद्यालयसमये विरामे वा भवतु, स मया कदापि न दृष्टः। परन्तु किञ्चित् कार्यम् अस्माभिः कर्तव्यमिति तावत् तत्र आफीस् द्वारा अस्माकं कृते लभ्यते चेत्, प्राप्यते चेत् झटिति अहं यत्र कुत्रापि ते अन्यत्र व्यापृताः भवेयुः तदा फ़ोन् कृत्वा एवं कार्यक्रमः अस्ति, भवतां तावत् आशयः कः, भवन्तः कदा आगच्छन्ति, विश्वविद्यालये सन्ति वा, नो चेत् कदा आगच्छन्ति इति विचार्य कर्तव्यम्। एतत् तावत् कार्याणि द्वारा वैयक्तिकरूपेण कश्चन अपराधः मया कृतश्चेत् अयं जनः श्रीमद्भिः क्षन्तव्यः इति उक्त्वा नत्वा उपरमामि। धन्यवादाः। बहुत बहुत धन्यवाद प्रोफेसर आराम उदयन जी। देखिए, हम सभी इस बात को बहुत अच्छे से जानते हैं कि हमारे विश्वविद्यालय ने नेक एक्रेडिटेशन में A++ स्कोर हासिल किया। ये एक बहुत ऐतिहासिक घटना और इसके नियोजन में हमारा दर्शन संकाय सबसे अधिक अग्रणी रहा। आप सभी जानते हैं जब उसकी तैयारी चलती है, ऑन रिकॉर्ड है, तो ये कुलपति महोदय ने भी ये सबके बीच में कहा कि दर्शन संकाय से हमको कभी भी किसी पत्रावली में कभी विलंब नहीं हुआ, कोई भी चीज़ है, और उसका सबसे बड़ा श्रेय जाता है हमारे प्रोफेसर आनंद। इस बात का मुझे बहुत खुश हो रहे हैं, संतुष्टि हो रहे हैं, क्योंकि आगामी भावी डीन ऐसा बोल रहे हैं तो ये भी ऐसा ही
ये एक स्ट्रेटजी होती है किसी भी कार्य को करने की, बैठ करके कैसे सबसे सहयोग कार्य को देना। लेना है। और हमारे ही संकाय के विष्णुपद महापात्र जी, स्वयं मैं, हाँ। ये कोर कमेटी में रहे और दर्शन संकाय को सबसे अच्छा माना गया कि इन्होंने सारे काम जल्दी किए और तीव्रता से की, और उसकी प्रस्तुति भी बहुत अच्छी नैक कमेटी के समक्ष रही। तो जो विश्वविद्यालय को नैक A++ मिला, उसमें दर्शन संकाय की बहुत महंगी भूमिका रही। अब मैं धन्यवाद ज्ञापन के लिए मैं श्रुति से, अभी विजय जी चले गए हैं, लेकिन मैं श्रुति से निवेदन करूंगा कि वो संक्षेप में धन्यवाद ज्ञापन करके इस कार्यक्रम को संपन्न करें। नैक के बाद में इन्होंने बोल दिया, इसलिए मैंने बोलना मैं चाहता हूँ। हमारा संकाय के टीम ने विजिट नहीं किया है। इसके कारण क्या है पता है? मैंने पूछा है ऐसा डीन होने के नाते, उन्होंने बोला आपने जो किया है उसमें एक भी दोष नहीं, इसलिए आपके पास नहीं आने का मतलब ही नहीं था। ये नहीं आया, ये प्रमाण है हमारा, ये मतलब नहीं।